गिरिधार अष्टकम्। त्रैलोक्यलक्ष्मी मरदभुत्सुरेश्वरो यदा गणैरन्तकरैर्बवर्षः तदा करोद्यः स्वबलेन रक्षणं तं गोपबालं गिरधारिणं भजे। यः पाययन्ति मदिरुह्य पूतानां स्तन्यं पपौ प्राणपरायणः शिशुः जगान वातायितदैत्यपुङ्गवं तं गोपालं गिरिधारिणं भजे। नन्दव्रजं यः स्वरुचेन्द्रिरालयं चक्रे दिवीशां दिवि मोहवृद्धये गोगोपगोपीजन सर्वसौख्यकृतं गोपबालं गिरिधारिणं भजे। यं कामदोग्धीर्गगनाह्यतैर्जलैः स्वज्ञातिराज्ये मुदिताभ्यषिञ्चत् गोविन्दनामोत्सव कृद्व्रजौकसां तं गोपबालं गिरिधारिणं भजे। यस्याननाब्जं व्रजसुन्दरीजनां दिनक्षये लोचनषट्पदैर्मुदा पिबन्त्यधीरा विरहातुरा भृशं तं गोपबालं गिरिधारिणं भजे। वृन्दावने निर्जरवृन्दवन्दिते गाश्चारयन्त्यः कलवेणुनिस्वनः गोपाङ्गनाचित विमोहमन्मतस्तं गोपबालं गिरिधारिणं भजे। यः स्वात्मलीला रसदित्सया सतामाविच्चकाराग्निकुमारविग्रहं श्रीवल्लभाद्वानुश्रुतैकपालकस्तं गोपबालं गिरिधारिणं भजे। गोपेन्द्रसूनोर्गिरिधारिणोष्टकं पठतेदिदं यस्तदनन्यमानसः समुच्यते दुःखमहार्णवात् वृषं प्राप्नोति दास्यं गिरिधारिणे ध्रुवं। प्रणम्य सम्प्रार्थयते तवाग्रतस्त्वदङ्घ्रिरेणुं रघुनाथनामकः श्रीविठ्ठलानुग्रह लब्ध सन्मतिस्तत् पूरयैतस्य मनोरथार्णवम्।